Chapter 10, Sloka 27. Ucche Shravasamashvanam. Ucche Shravasamashvanam. Ucche Shravasamashvanam. Vidhiman Amritodbhavam. Vidhiman Amritodbhavam. Vidhiman Amritodbhavam. Ucche Shravasamashvanam. Vidhiman Amritodbhavam. उच्चे श्रवसमश्वानां विद्धिमानामृतोद्भवम् उच्चे श्रवसमश्वानां विद्धिमानामृतोद्भवम् उच्चे श्रवसमश्वानां विद्धिमानामृतोद्भवम् उच्चे श्रवसमश्वानां विद्धिमानामृतोद्भवम् ऐरावतं गजेन्द्राणाम् ऐरावतं गजेन्द्राणाम् ऐरावतं गजेन्द्राणाम् नराणां च नराधिपम् नराणां च नराधिपम् नराणां च नराधिपम् ऐरावतं गजेन्द्राणाम् नराणां च नराधिपम् ऐरावतं गजेन्द्राणाम् नराणां च नराधिपम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् उच्चे श्रवसमश्वानां विद्धिमान् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम्. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.